वागर्थविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। जगतः पितरौ वागर्थविव सम्पृक्तौ पार्वती परमेश्वरौ प्रणम्य अद्यतन वर्गस्य आरम्भं कुर्मः। आदौ कालिदासस्य वचनं स्मृत्वा अग्रे अलङ्कारं प्रति गच्छामः। वयं जानीमः आश्रमचतुष्टयम् अस्ति इति। ब्रह्मचर्य, गृहस्थ, वानप्रस्थ, सन्यास इति आश्रमचतुष्टयम् अस्ति इति। तन्मध्ये गृहस्थाश्रमस्य विषये कालिदासः एवं वदति, सर्वोपकारक्षमम् आश्रमम् इति। सर्व उपकारक्षमम् आश्रमम् नाम अत्र गृहस्थाश्रमं वदति। अन्यत्रयाणाम् आश्रमाणां साहाय्यं करोति गृहस्थाश्रमं। नाम गृहस्थाश्रमम् अथवा गृहस्थाश्रमे सन्ति गृहस्थाः सन्ति, तेषां धर्मः अस्ति अन्य आश्रमस्थानां पोषणम् इति। ब्रह्मचारिणां, वानप्रस्थाश्रम जनानां, सन्यासिनां च पोषकाः सन्ति गृहस्थाः। अतः एव सर्व उपकारक्षमम् आश्रमम् इति कालिदासः रघुवंशमहाकाव्ये वदति। एषः विषयः अथवा एषः विचारः वेदकालात् अस्त्येव। समानविचारं तिरुक्कुरळ् मध्ये वयं द्रष्टुं शक्नुमः। इल्वाळ्कै इति पृथक् अधिकारः अस्ति। तस्मिन् अधिकारे तिरुवळ्ळुवर् वदति, इल्वाழ்வான் என்பான் இயல்புடைய மூவர்க்கும் நல்லாற்றின் நின்ற துணை इति। नाम समानार्थः एव। इल्वाழ்வான் என்பான் மூவர்க்கும், இயல்புடைய மூவர்க்கும் நல்லாற்றின் நின்ற துணை। यः गृहस्थाश्रमे अस्ति अथवा गृहस्थाः सन्ति, ते अन्यत्रयाणाम् आश्रमस्थानां धर्मपरिपालनार्थं, कारणम् अन्ये धर्मपरिपालनं कुर्वन्ति, तादृश धर्मपरिपालकानां परिपोषणं करोति गृहस्थाश्रमस्थः इति। अतः संस्कृतभारत्याः कार्यकर्तारः अधिकाः गृहस्थाः सन्ति। अस्माकं पूर्णकालिकानां पोषणम् अस्माकं कार्यमस्ति। अन्य कार्यकर्तॄणां, ज्येष्ठानां कार्यकर्तॄणां, सन्यासिनां सर्वेषां, कारणं बहुविधजनाः संस्कृतभारती मध्ये कार्यं कुर्वन्ति कार्यकर्तारः। अतः गृहस्थाश्रमे ये सन्ति तेषां विशेष उत्तरदायित्वमस्ति अन्येषां सर्वेषां पोषणम्। अतः कालिदासोक्तिं मनसि निधाय तं धर्मं वयम् अनुपालयामः। अस्मिन् वर्गे वयम् उपमालङ्कारमेव पश्यामः।
किन्तु कः विशेषः इत्युक्ते शास्त्रे यदस्ति तदनुसृत्य कालिदासः उदाहरणं ददाति, नाम शास्त्रमेव उदाहरणरूपेण ददाति इति। अत्र अद्य व्याकरणशास्त्रम् आश्रित्य कथं वर्णनं करोति, उपमालङ्कारस्य उपयोगं करोति कालिदासः इति अवलोकयामः। वयं जानीमः, यदा सन्धि विषये पठामः, आदेशः, आगमः इत्यादिकं पदम् आगच्छति, वयं जानीमः एव। अत्र आदेशरूपेण यदस्ति तस्मिन् विषये उल्लेखं करोति। धातोः स्थान इवादेशम् इति प्रयोगं कृतवान् अस्ति उदाहरणरूपेण कालिदासः। धातोः स्थाने इव आदेशम् इति। तस्य विवरणं पश्यामः। तत्पूर्वं सन्दर्भं वदामि, सन्दर्भं दृष्ट्वा अनन्तरम् उदाहरणस्य परिशीलनं कुर्मः। रामः वालिनं हत्वा मारयित्वा तस्य राज्यं, तस्य स्थानं सुग्रीवाय ददाति, नाम सुग्रीवं तस्मिन् स्थाने उपावेशयति। श्रीरामः वालिनं हत्वा सुग्रीवं तत्स्थाने उपावेशयति, नाम पूर्वं वाली एव पूर्णकिष्किन्धायाः अधिपतिः आसीत्। तत्र प्रमुखस्थाने अथवा सिंहासने परिपालन रूपेण, परिपालकरूपेण भवितुम् इच्छति सुग्रीवः, तथापि वाली स्थानं न ददाति, सर्वथा युद्धं करोति सहोदरेण सह। अन्ते यदा रामः आगतवान् तत्र वालिनं हत्वा तत्स्थानम् आधिपत्यं, तत्स्थानस्य आधिपत्यं सुग्रीवाय प्रयच्छति इति। अत्र वालिनः स्थाने सुग्रीवम् उपावेशयति, एषः एव सन्दर्भः। इदानीं चिन्तयतु, कल्पनां करोतु, एकं सिंहासनमस्ति, सिंहासने पूर्वं वाली उपविशति। इदानीं रामः किं करोति? वालिनं निष्कास्य तत्र सुग्रीवम् उपावेशयति, एषः एव सन्दर्भः। नाम उपमेयम् एतदेव। एतस्य विवरणम् अथवा इतोपि सम्यक् प्रतिपादयितुम् एकम् उपमालङ्कारम् अथवा एकम् उपमानं ददाति, शास्त्ररीत्या ददाति। ये कालिदासस्य ग्रन्थान् पठन्ति तेषां सामान्यं व्याकरणस्य पृष्ठभूमिः भवत्येव। अतः व्याकरणशास्त्ररीत्या एकम् उदाहरणं ददाति कालिदासः। उदाहरणं किं? धातोः स्थाने आदेशम् इव। धातुः अस्ति, भ्वादयो धातवः इति वदामः। भू इति प्रथमम् अस्ति,
तदारभ्य तस्मिन् गणे ये सन्ति तत्सर्वं धातु इति नाम्ना व्यवह्रियते। तन्मध्ये अत्यंत परिचितं धातुं पश्यामः। अस् इति असभुवि अस् इति धातुः अस्ति। तत्र लकार रूपाणि यदा पश्यामः अस्ति स्तः सन्ति इति वर्तमानकाले भवति। किन्तु यदा भविष्यत्कालं पश्यामः तत्र अशिष्यति इति नास्ति, अस्यति इति नास्ति। किं रूपम् अस्ति? भविष्यति, भविष्यतः, भविष्यन्ति इति रूपम् अस्ति। कथम् एवम् आगच्छति? असु धातु मध्ये भू धातुः आगच्छति। कारणं पाणिनिः एकं सूत्रम् उक्तवान् अस्ति, अस्तेर्भूः इति। अस्तेर्भूः, हस्तेः भूः इति। नाम असु धातोः कुत्रचित् भूधातुः आदेशरूपेण आगच्छति इति। असु धातोः भूधातुः आदेशः भवति। तदेव धातोः स्थाने, अस् इति धातोः स्थाने भू इति धातुः आदेशरूपेण आगच्छति। अतः वयं भविष्यत्कालरूपं यदा पश्यामः भविष्यति, भविष्यतः, भविष्यन्ति इति। किन्तु मूलधातुः अस् धातुः अस्ति। अतः अस् धातोः स्थाने भविष्यत्कालरूपसिद्ध्यर्थं भू इति धातुः आदेशरूपेण भवति। अस् स्थाने भू भवति। तत्र भू इति किम् इति वदामः? आदेशः, भू आदेशः। यथा अस् धातोः स्थाने भू आदेशं स्थापयामः रूपसिद्ध्यर्थम्, एवमेव रामः वालिनः स्थाने सुग्रीवम् उपावेशयत्। एवं वाली धातुः अस्ति, सुग्रीवः भू आदेशः अस्ति वालिनः स्थाने। यथा आदेशः इति वदामः वयं जानीमः, सामान्य स्मरणार्थं सर्वथा एवं वाक्यं पंडितः वदन्ति, शत्रुवत् आदेशः मित्रवत् आगमः इति। नाम यदा एकः महाराजः अन्यस्य राज्यं गत्वा युद्धं कृत्वा तस्य स्थान आक्रमणं करोति, तस्मात् स्थानात् तत्रत्य राजानं निष्कास्य तत्स्थाने एषः उपविशति। एवमेव शत्रुवत् आदेशः, शत्रुः यथा करोति तथा आदेशः भवति। एकस्य अक्षरस्य अथवा वर्णस्य स्थाने अन्यवर्णः आगच्छति इति। व्याकरणरीत्या प्रसिद्धः एव विषयः आदेशविषयः, तदेव अत्र उपमानरूपेण कालिदासः दत्तवान् अस्ति। अत्र श्लोकं पश्यामः। सहत्वा वालिनं वीरः तत्पदे चिरकाङ्क्षिते धातोस्थान इवादेशं सुग्रीवं सन्निवेशयत्। सः नाम अत्र रामः।
कीदृशः सः वीरः वीरः रामः वालिनं हत्वा वालिनं मारयित्वा तत्पथे तस्य स्थाने वालिनः स्थाने सुग्रीवं सन्निवेशयत् उपावेशयत् तस्मिन् स्थानविषये तस्य बहु आकांक्षा आसीत् प्रतीक्षमाणः आसीत् चिरकांक्षिते बहुकालात् निरीक्षमाणः तत्स्थानं भवति वा न वा तत्स्थाने अहं तत्र उपवेष्टुमिच्छामि इति सुग्रीवस्य इच्छा अतः कालिदासः वदति तत्पदे चिरकांक्षिते तत्स्थाने सुग्रीवं सन्निवेशयत् उपावेशयत् वाली तस्य स्थाने सुग्रीवः इदानीम् अस्ति धातुः अस्धातुः अस्ति तस्य स्थाने भूधातुः आगच्छति धातोः स्थाने इव आदेशम् यथा धातोः अस्धातोः स्थाने आदेशं भू आदेशं स्थापयामः तथा रामः सुग्रीवं वालिनः स्थाने स्थापितवान् तत्पदे स्थापितवान् पश्यतु अत्यंत सरल वाक्यैः स्वविचारम् उक्तवान् अस्ति कालिदासः तस्य अपेक्षया तस्य उदाहरणम् अत्यन्तं सरलम् उदाहरणम् पाणिनेः एकस्य सूत्रस्य विवरणमिव सः दत्तवान् अस्ति तस्य उदाहरणम् इति अस्तेर्भूः इति सूत्रस्य उदाहरणमस्ति एषः श्लोकः अतः कथं शास्त्र विषयमपि सरलतया प्रदर्शयति उदाहरण रूपेण उपमा रूपेण प्रदर्शयति कालिदासः इति अवगच्छामः अतः एव सः कविवरः कविकुलगुरुः इति विख्यातः जातः एतस्य श्लोकस्य व्याख्यान संदर्भे मल्लीनाथः आदेश विषये एवं उक्तवान् अस्ति आदेशो नाम शब्दान्तरस्य स्थाने विधीयमानं शब्दान्तरम् अभिधीयते एकस्य शब्दस्य अथवा वर्णस्य स्थाने अन्यवर्णः आगच्छति एतदेव मल्लीनाथः स्वभाषया व्याख्याने उक्तवान् अस्ति एवं अत्यंत सरल रूपेण व्याकरणांशं प्रदर्शितवान् अस्ति कालिदासः धातोः स्थान इवादेशम् इति अतः वयं यद्यपि सामान्यं विषयं व्याकरणे जानीमः किन्तु शास्त्रस्य आश्रयणं कृत्वा कालिदासः स्वकवितां रचयति इति ज्ञात्वा अस्माकं सर्वेषाम् आनन्दः भवत्येव तत्र लवलेशोऽपि संशयः नास्ति पुनः एकवारं श्लोकं वदामि सहत्वा वालिनं वीरः तत्पदे चिरकांक्षिते धातोस्थान इवादेशं सुग्रीवं सन्निवेशयत् एवं अग्रिम
श्लोके अपि शास्त्र विचारः प्रतिपादितः कालिदासेन। श्लोकः एवम् अस्ति, यः कश्चन रघूनां हि परमेकः परन्तपः अपवाद इवोत्सर्गम् व्यावर्तयितुमीश्वरः। यः कश्चन रघूनां हि परम् एकः परन्तपः अपवादः इव उत्सर्गं व्यावर्तयितुम् ईश्वरः इति। संदर्भः कः? यदा श्रीरामः राज्य परिपालनं करोति, अस्मिन् संदर्भे मुनिवराः तस्य समीपम् आगत्य निवेदनं कुर्वन्ति। लवणासुरः इति एकः अस्मान् सर्वान् पीडयति, अस्मान् रक्षतु भवान् इति। अतः श्रीरामः शत्रुघ्नं तस्य असुरस्य वधार्थं, लवणासुरस्य वधार्थं प्रेषयति। किमर्थं शत्रुघ्नं प्रेषयति? नाम्ना एव ज्ञायते, शत्रून् हन्ति तादृश सामर्थ्यवान् अस्ति शत्रुघ्नः। अतः रामः शत्रुघ्नं प्रेषयति। अस्मिन् श्लोके परन्तपः अत्यंत पराक्रमशाली, शत्रूणां बाधनं कृत्वा बाधां कर्तुं समर्थः इति। न केवलं शत्रुघ्नः इति न, रघुकुलजातानां, रघुवंशजानां सर्वेषां महाराजानां एषः गुणः, विशिष्टः गुणः अस्ति। अतः एव वदति, यः कश्चन एकः, यः कोऽपि एकः रघूनां, रघुवंशजानां मध्ये एकः अस्ति, यः कोऽपि अस्ति, सः कीदृशः भवति? विशिष्टः भवति। परन्तपः, शत्रोः मारणं कर्तुं समर्थः, पराक्रमशाली भवति। अतः शत्रुः सामान्यः भवति, कारणं रघुकुल वंशजानां मध्ये अथवा पुरतः स्थातुं सः न शक्नोति, ते तु विशिष्टाः। अतः यः कोऽपि, यः कश्चन अस्ति रघुवंशे, सः परन्तपः एव, पराक्रमशाली एव, विशिष्टः भवति। तस्य पुरतः शत्रुः न तिष्ठति। अतः यः कश्चन रघूनाम् एकः परं, परन्तपः सः, परं नाम शत्रुं जेतुं पराक्रमशाली भवति। अतः अत्र रघुकुल वंशे जातः यः कश्चित् राजा, सः कीदृशः अस्ति? पराक्रमशाली अस्ति, अतः विशिष्टः अस्ति। यथा तस्य पराक्रम गुणः अस्ति, तादृशः गुणः शत्रोः निकटे नास्ति। अतः शत्रुः तु सामान्यः,
रघुकुल जातः राजा तो विशिष्टः, सर्वथा विशिष्ट गुणयुक्तः एव जयं प्राप्नोति, तस्यैव जयः भवति, सामान्यस्य न भवति। अतः अस्मिन् सन्दर्भे विशिष्ट गुणयुक्तस्य रघुवंशजातस्य राज्ञः महत्त्वं वर्णयति कालिदासः। कथं वर्णयति? शास्त्ररीत्या वर्णयति। सामान्यं शास्त्रे विधिद्वयं भवति, सामान्य विधि, विशेष विधि इति। यद्यपि सामान्य विधिः अस्ति, किन्तु यदा विशेष विधिः भवति तदा सामान्य विधिः न तिष्ठति तत्र। अतः विशेष विधिः सामान्य विधिं बाधते। प्रतिदिनं वेळात्रयं खादतु सामान्य विधिः अस्ति, किन्तु एकादशी दिने न। एकादशी व्रतदिनम् अस्ति, तस्मिन् दिने मा खादतु। अतः अस्माकम् आचारे, व्यवहारे, जीवन व्यवहारे यदा पश्यामः, नित्यजीवने, प्रतिदिन जीवने वयं खादामः। प्रतिदिन खादनं सामान्य विधिः। एकादशी दिने व्रतमस्ति, व्रताचरणं, तस्मिन् दिने आहारः नास्ति, भोजनं नास्ति, निराहारः। अतः सामान्य दिने प्रतिदिनं खादनम् इति सामान्य विधिः, किन्तु एकादशी दिने आहारः नास्ति इति विशेष विधिः। कस्य प्राधान्यं भवति? विशेष विधेः प्राधान्यं भवति। अतः अत्र शत्रुः सामान्यः अस्ति, रघुकुल वंशजः विशिष्टः अस्ति। अतः कस्य प्राधान्यं भवति? रघुकुल वंशजस्य एव प्राधान्यं भवति। अतः एवं वदति कालिदासः, अपवादः इव उत्सर्गं व्यावर्तयितुम् ईश्वरः। अपवादः समर्थः अस्ति। नाम अपवादः नाम विशेष विधिः इति चिन्तयति। उत्सर्गः नाम सामान्य विधिः। सामान्य विधिः अस्ति, तस्मिन् सन्दर्भे विशेष विधिः अपि आगच्छति इति चिन्तयतु। कस्य प्रयोगः करणीयः? कस्य बलं भवति इति चेत् विशेष विधेः एव बलं भवति, नाम प्राधान्यं भवति। सामान्य विधेः स्थाने विशेष विधिमेव वयं स्वीकुर्मः। अतः अपवादः उत्सर्गं यथा व्यावर्तयितुम् ईश्वरः अस्ति तथा सामान्य विधिं बाधते विशेष विधिः। अपवादः उत्सर्गं बाधते। सामान्य जीवने वयं पश्यामः एव। चिन्तयतु, वयं मार्गे गच्छामः, वाहने गच्छामः, तत्र सिग्नल् भवति। सिग्नल् अनुगुणं गन्तव्यमिति नियमः। किन्तु
यद्यपि रक्त दीपः ज्वलति तदा सर्वैः स्थातव्यमेव, न गन्तव्यम्। यदा एम्बुलेन्स् आगच्छति अथवा फैर् स्टेशन् तः वाहनम् आगच्छति तेषां कृते सः नियमः नास्ति, तैः गन्तुं शक्यते। विशेषविधिः अस्ति। सामान्यविधिः कः? यः वाहनं चालयति तेन सिग्नल् अनुसृत्य गन्तव्यम् इति। रक्तवर्णदीपः ज्वलति तदा स्थगनीयम् इति नियमः। एषः नियमः आपत्काल सुरक्षणार्थं चिकित्सालयं नयति रुग्णं, तस्य वाहनस्य नियमः एषः नास्ति। एवं फैर् स्टेशन् तः त्वरया गच्छति संरक्षणार्थं, जनसंरक्षणार्थम्, अतः सामान्यविधिः तत्र न भवति। सामान्यविधिम् उल्लङ्घ्य ते गच्छन्ति एव, कारणं विशेषविधिः अस्ति। एवमेव शास्त्रेषु अपि सामान्यनियमाः भवन्ति, विशेषनियमाः भवन्ति। यत्र विशेषनियमाः आगच्छन्ति तेषामेव प्राधान्यं भवति। अस्माकं वर्गेषु वयं पठितवन्तः, पत्राचारवर्गेषु वयं पठितवन्तः, तादृशानि उदाहरणानि अत्र प्रतिपादयितुम् इच्छामि। पश्यतु, पति इति शब्दः अस्ति। सामान्यं शब्दं वयं पठामः। हरिशब्दः अस्ति, इकारान्तः पुल्लिङ्गः हरिशब्दः। पतिशब्दः इकारान्तः पुल्लिङ्गः पतिशब्दः एव। किन्तु यदा विभक्तिरूपं पश्यामः तत्र भेदः भवति। विशिष्य वदामि, तृतीया विभक्ति एकवचने हरिणा, हरिभ्यां, हरिभिः, हरिणा इति आगच्छति। किन्तु पतिशब्दे पतिना इति न, पत्या, पत्या, पतिभ्यां, पतिभिः। अतः कुत्रचित् भेदः अस्ति। अतः हरिशब्दात् पतिशब्दः भिन्नः इति सामान्यनियमः। किन्तु यदा समासान्ते पतिशब्दः आगच्छति तदा तस्य पदस्य रूपं, विभक्तिरूपं हरिशब्दवत् भवति। हरिशब्दः यथा भवति तथा। सीतापतिः इति वदामः, तस्य विभक्तिरूपं कथं भवति? हरिशब्दः यथा भवति तथा। तृतीया मध्ये हरिणा, किन्तु पतिशब्दे पृथक् यदा पति इति भवति पत्या इति अस्ति किल, किन्तु अत्र सीतापतिना इत्येव। अतः विशेषविधिः कः? अत्र पतिशब्दः समासान्ते यदा भवति तदा तस्य विभक्तिरूपं हरिशब्दवत् इति। अतः समासान्ते पतिशब्दप्रयोगः यत्र यत्र भवति तत्र हरिशब्दवत् एव रूपप्रयोगः भवति। तदेव करणीयम्। सामान्यविधेः स्थाने तत् बाधां कृत्वा विशेषविधिः तत्र तिष्ठति। एवमेव राजन् शब्दः अस्ति। नकारान्तः पुल्लिङ्गः राजन् शब्दः। राजा, राजानौ, राजानः इति रूपम् आगच्छति। राजन् शब्दस्य रूपम् एवम् अस्ति, किन्तु विशेषविधिः वदति समासान्ते राजन् शब्दः यदा भवति तदा अकारान्तः पुल्लिङ्गः भवति इति। महाराजः,
राजन् शब्दः समासान्ते आगच्छति, अतः अकारान्तः पुल्लिङ्गः भवति महाराजः। शिबिरेषु वयं राजा इति स्थाने महाराजः इत्येव प्रयोगं कुर्मः। कारणं किम्? अकारान्तशब्दः सरलः अस्ति, अतः निर्दोषतया छात्राः प्रयोगं कर्तुं शक्नुवन्ति, अतः महाराजः इत्येव वयं वदामः। विशेषविधिः सामान्यविधिं बाधां कृत्वा, विधेः बाधां कृत्वा विशेषविधिः तिष्ठति, प्रधानरूपेण तिष्ठति। एवमेव रात्रिशब्दः अस्ति, एकः विशेषविधिः अस्ति। संख्यया सह समासे रात्रिशब्दः आगच्छति, तदा रात्रिशब्दः नपुंसकलिङ्गत्वं स्वीकरोति। सः शब्दः नपुंसकलिङ्गशब्दः भवति। त्रिरात्रं, नवरात्रं, पञ्चरात्रं, नवरात्रि इति वदामः। सामान्यं प्रान्तीय प्रयोगेन वयं वदामः, किन्तु शास्त्ररीत्या नवरात्रम् इत्येव। त्रिरात्रं जाह्नवीतीरे पञ्चरात्रं तु यामुने इति एकः श्लोकः अस्ति। तत्र त्रिरात्रं, पञ्चरात्रम् एवं नवरात्रं विशेषविधिः भवति। यदा रात्रिशब्दस्य प्रयोगं कुर्मः, यदा विशेषविधिं समासान्ते कुर्मः, विशेषविधिः अस्ति, तदा नपुंसकलिङ्गप्रयोगः भवति। एवं शास्त्रे यदुक्तं तं विषयम् आश्रित्य कालिदासः स्वकाव्ये यत्र यत्र साध्यम् अस्ति तत्र तत्र प्रदर्शयति। अत्र अपवाद इव उत्सर्गम् व्यावर्तयितुम् ईश्वरः अत्र समर्थः। अपवादः समर्थः भवति, स्थातुं योग्यः भवति। सामान्यविधिः न तिष्ठति। विशेषविधिः सामान्यविधिं बाधते इति तस्य सरलः अर्थः। एवं कालिदासः शास्त्रे यः अंशः उक्तः अस्ति, यः विषयः उक्तः अस्ति, तं विषयं मनसि निधाय स्वकाव्येषु उचितसन्दर्भे प्रदर्शितवान् अस्ति। अतः केवलं रस आस्वादनम् इति न, शास्त्र आस्वादनार्थमपि अवकाशं कल्पितवान् अस्ति कालिदासः। तदर्थं वयं सर्वे भाग्यशालिनः। कारणं किं? कालिदासस्य काव्येषु विद्यमान श्लोकानां कतिचन श्लोकान् पठनार्थं भगवान् ईश्वरः अवकाशं कल्पितवान् अस्ति, भाग्यं दत्तवान् अस्ति। अतः वयं भाग्यशालिनः। निरन्तरं वयं वागर्थाविव सम्पृक्तौ जगतः पितरौ नत्वा रसास्वादनं, शास्त्रास्वादनं कर्तुं प्रार्थनां कुर्मः। वदतु संस्कृतं, जयतु भारतं। नमस्कारः।